ॐ श्रीपरमात्मने नमः अथ प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतान् पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्थं तां ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मधर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागवमस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुबुद्ध पितामहः सिंहनादं विघ्नोच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाष्टभैर्यश्च पणवानकगोमुखाः सहसैव्याव्यहन्यन्त सशब्दस्तु मुलोऽभवत् तथ श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मवृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मः पृथक् पृथक् नघोषोधार्तराष्ट्राणां हृदयानि व्यधारयत्
नभश्च पृथ्वीं चैव कुमुलो व्यनुनादयन् अतः व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्धं य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेऽहं एतत्र समागतः धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेण भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यस्थितान् पार्थः पितृनतपितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तान् त्यक्तैव परिदह्यते न च शक्नोऽप्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च स इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुराः पुत्राः शालासम्बन्धिनस्तथा एतान् हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य एतौ किं नु महीकृते निहत्य धार्तराष्ट्रान्नः का प्रीतिस्या जनार्दन पापमेवाश्रयेदस्मान् अत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् सभान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्
Katham nagneyat masma bihi papa dasma nivartitum ulakshaya krutam dosham prapashyat dhir janardana ulakshaye pranashyanti kuladharmah sanatanah dharme nashte kulam krutnam adharma bhivavat yut adharma bhivavat krishna pradushyanti kulastriyah Rishu dushta suvarshneya jayate varna sankarah sankaro naraka eva ulaghnanam kulasya cha patanti pitaro yesham lupta pindodaka kriyah doshairetaih ulaghnanam varna sankara karakaihi उत्साध्यन्ते जाति धर्माः कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्यानां जनार्दन नरके नियतं वासः भवतीत्यनुशुष्टुमा अहो बत महत्पापं कर्तुं व्यवसिता वयम् Yadraja sukhalo bhena antum swajana mudhyataha Yadi mama pratikaram ashastram shastra panayaha Dhartarashtrarane hanyuhu tanme kshemataram bhavet Sanjay uvacha eva bhuktvarjuna sankhet Rathopastha upavishat visrajya sasharam chapam shokasam vigna manasah Om Tatsaditi Srimad Bhagavad Gita su Upanishad su Brahma Vidyayam Yoga Shastre Sri Krishna Arjuna Samvade Arjuna Vishada Yogo Nama Prathamodhyayah.